Namaste devotees. Mother Goddess Lakshmi emerged from Ksheer Sagar during Phalguna Masa. Today it is first Shukravar of Phalguna Masa, and today let's listen to a very rare Mother Goddess Lakshmi mantra. This mantra is told by Lord Narayan. By listening to this rare and powerful mantra today with devotion for complete 108 times, all financial problems will be solved, protection will be obtained, Punya Phala will be obtained, wishes will be fulfilled, good name and fame will be obtained along with luxurious life. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also comment as Om Shri Lakshmiye Namaha. धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः पुण्यबीजं च महतां कवचं परमाद्भुतम्। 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 धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। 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 पुण्यबीजं च महतां कवचं परमाद्भुतम्।